समधिकृत्य जायमाने अस्मिन् पाठे सम्बद्धानां भवतां समेषां विदुषां छात्राणां पुनरेकवारं हार्दं स्वागतम् अभिनन्दनम्। गतदिने अस्माभिः पश्य मृगो धावति इति वाक्यं समधिकृत्य वैयाकरणानां मतम् अथ च नैयायिकानां मतं प्रतिपादितम्। अनयोर्मतयोर्मध्ये यदा अस्माभिः वैयाकरणमतम् अङ्गीक्रियते तदा पश्य मृगो धावति इति पदसमूहस्य एकवाक्यत्वं भाष्यकारादिसम्मतं जायते। यदा च अस्माभिः नैयायिकसम्मतः प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियते तदा पश्य मृगो धावति इति वाक्यस्य स्वरूपं न भवति, अस्य पदसमूहस्य एकवाक्यत्वं नोपपद्यते। पुनश्च आख्यातस्थले तिङन्तस्थले प्रत्ययार्थमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियते तदापि पश्य मृगो धावति इति वाक्यस्वरूपं न स्यात् इति प्रतिपादितम्। पुनश्च व्यापारमुख्यविशेष्यकः शाब्दबोधस्य अथवा क्रियामुख्यविशेष्यकः शाब्दबोधस्य अङ्गीकारादेव पचति भवति, पक्ष्यति भवति, त्वं पचसि भवति इत्यादीनां वाक्यानां साधुत्वं भवति। नैयायिकानां नये एतेषां वाक्यानां साधुत्वं न स्यात् इति प्रतिपादितम्। पुनश्च एकः विषयः इतः प्रागागतः। पश्य मृगो धावति इत्यत्र वैयाकरणानां नये धात्वर्थस्य प्रधानीभूतस्य धावनस्य कर्मत्वेन दृशिक्रियायाम् अन्वयो भवति। क्रियावाचकस्य धातुः तस्य अप्रातिपदिकत्वात् द्वितीयायाः आपत्तिर्नास्ति। नैयायिकनये प्रथमान्तार्थस्य मुख्यविशेष्यस्य मृगपदार्थस्य दृशिक्रियायां कर्मत्वेन अन्वयाङ्गीकारे कर्मवाचकं मृगेति प्रातिपदिकं तस्मात् प्रातिपदिकात् द्वितीयायाः आपत्तिः स्यात्। एवञ्च धावति मृगं पश्य इति अनिष्टं रूपं प्रसज्येत। अतः नैयायिकमतम् अस्माभिः भाष्यकारानुयायिभिः वैयाकरणैः नैयायिकमतं नैव अङ्गीकार्यं न आदर्तव्यम् इत्युक्तमासीत्। भवेन्नाम वैयाकरणमतमेव अङ्गीक्रियतां, तथापि एकः प्रश्नः समायाति। पश्य मृगो धावति, अत्र पश्य इत्यत्र दृशिक्रियायां यदा कर्मत्वेन धावनस्य अन्वयः भवति तदा कर्मत्वं प्रकारतया भासते, आहोस्वित् संसर्गतया भासते इति प्रश्नः समायाति। इदानीं प्रकारताभानं किं, संसर्गताभानं किम् इति पूर्वम् अवगन्तव्यम्। यतो हि अग्रे सैव विचारः प्रवर्तते, तथा च ग्रन्थपङ्क्तिमहं पूर्वं पठामि। अयं तु विशेषः तिङन्तोपस्थापितायाः क्रियायाः क्रियान्तद्भिः सर्वैः विद्वद्भिः पक्षद्वयं श्रुतं वर्तते। नायं पक्षः कश्च नूतनः, तथापि तत्र कथं वैयाकरणानां सम्मतिः किं वा मतम् इदानीं प्रतिपादनीयम्। एते ग्रन्थकाराः मनोरमाकाराः वदन्ति धावति इत्यनेन उपस्थापितस्य धावनस्य यदा कर्मत्वेन पश्य इत्यत्र अन्वयः दृशिक्रियायाम् अन्वयः तदा कर्मत्वभान विषये पक्षद्वयम् अत्र वक्तुं शक्यते। शब्दाध्यारवादिमते कर्मत्वं कथं भासते, अर्थाध्यारवादमते कर्मत्वं कथं भासते इति प्रश्नः आगतः। तदा वदति ग्रन्थकारः मनोरमाकारः, शब्दाध्यारवादिमते धावनस्य यत् कर्मत्वं दृशिक्रियायां प्रतीयते तच्च कर्मत्वम् इदानीं संसर्गतया एव प्रतीयते शब्दाध्यारवादिमते। अर्थाध्यारवादिमते प्रकारत्वेपि इष्टापत्तिः, अर्थात् अर्थाध्यारवादिनये अत्र कर्मत्वं प्रकारत्वं संसर्गत्वम् उभयथापि वक्तुं शक्यते। अर्थात् कर्मत्वभानं संसर्गविधयापि भवितुमर्हति, प्रकारविधयापि भवितुमर्हति। इदम् अवगन्तव्यं। पुनरेकवारं वदामि। शब्दाध्यारवादे
अत्र प्रतीयमानं कर्मत्वं संसर्गतया एव प्रतीयते, प्रकारतया न प्रतीयते शब्दाध्यारवादिनये। अर्थाध्यारवादे अत्र कर्मत्वं प्रकारतयापि प्रतीयते, संसर्गतयापि प्रतीयते इति इदानीम् उक्तम्। प्रश्नः भवति, कस्तावत् शब्दाध्यारवादः, कस्तावत् अर्थाध्यारवादः? शब्दाध्यारवादेन किं तात्पर्यम्, अर्थाध्यारवादेन किं तात्पर्यम्? कस्तावत् दार्शनिकः शब्दाध्यारवादी, कस्तावत् दार्शनिकः अर्थाध्यारवादी? त्रैः क्रमेण इदम् अहं वच्मि। श्रुतमेव भवद्भिः। तत्र शब्दाध्यारवादिनः नैयायिकाः। नैयायिकानां मते शब्दम् अध्याहृत्य ततः अर्थोपस्थितिः, तदनन्तरं संसर्गबोधः, शाब्दबोधः। यथा द्वारम् इत्युच्यमाने पिधेहि इति क्रियापदं शब्दः अध्याह्रियते, तेन उपस्थिता या पिधानक्रिया तस्यां पिधानक्रियायां द्वारपदार्थस्य कर्मत्वेन अन्वयात् द्वारकर्मकं पिधानम् इति बोधः भवति। अर्थात् तत्र शब्दाध्यारं विना अर्थोपस्थितिर्या भवति येन केनापि रूपेण सा उपस्थितिः शाब्दबोध प्रयोजिका न भवति इति नैयायिकमतम्। यथा घटम् इति उक्तम्। घटम् इति उच्यमाने आनयनादिरूपस्य अर्थस्य अपेक्षा भवति। तत्र प्रकरणादिकमपि कारणं भवति, प्रकरणज्ञानं। तत्र आनय इति पदस्य शब्दस्य पूर्वम् अध्याहारः, शब्दस्य ज्ञानानन्तरं तेन या अर्थोपस्थितिः ताम् अर्थोपस्थितिं कारणं मत्वा अनन्तरं शाब्दबोधं निर्वाहयन्ति नैयायिकाः। एकः न्यायः अपि वर्तते, न हि शाब्दम् अशाब्देन अन्वेति। शब्दनिष्ठ शक्तिज्ञानाधीन उपस्थिति विषयस्य शब्दनिष्ठ शक्तिज्ञानाधीन उपस्थिति विषयेण साकम् अन्वयः भवति, न तु येन केनापि उपस्थितस्य शाब्दबोधे भानं न भवति। अन्यथा घटपदश्रवणानन्तरं यथा इच्छारूपशक्तिसम्बन्धेन उपस्थितस्य घटपदार्थस्य शाब्दबोधे भानं भवति, तथैव समवायादिसम्बन्धेन उपस्थितस्य आकाशस्यापि शाब्दबोधे भानं स्यात्। अतः शब्दज्ञानाधीना या अर्थोपस्थितिः सा एव अर्थोपस्थितिः शाब्दबोधं प्रति कारणम्। अतः शब्दाध्यारवादिमते सर्वत्रैव शब्दज्ञानं कृत्वा शब्दज्ञानानन्तरं या अर्थोपस्थितिः ताम् अर्थोपस्थितिमादाय शाब्दबोधः इति मतं नैयायिकानां वर्तते। मीमांसकाः अर्थाध्यारवादिनः, वयञ्च वैयाकरणाः अर्थाध्यारवादिनः। मीमांसकाः वदन्ति द्वारम् इति उच्यमाने पच गच्छ इत्यादि क्रियापदं नैव अध्याह्रियते। पिधेहि इति क्रियापदमेव कथम् अध्याह्रियते इति प्रश्नः भवति। तदा इदमेव नैयायिकेन वक्तव्यं, पूर्वम् अर्थस्मृतिः अर्थबुद्धिर्भवति, अर्थानुकूलः अर्थप्रतीतिजनकः, तदनन्तरं शब्दस्य बुद्धिः। अन्यथा यस्य कस्यचिदपि शब्दस्य तत्र अध्यारः स्यात्, किन्तु एवं न दृश्यते। पिधेहि इति क्रिया योग्यक्रियापदमेव तत्र अध्याह्रियते, तेन इदं भाति आदौ अर्थबुद्धिः अनन्तरं शब्दबुद्धिः। तर्हि शब्दाध्यारस्य कृते अर्थबुद्धिः करणीया एव। अतः अर्थोपस्थितिः तत्र वर्तते एव। तेनैव शाब्दबोधस्य निर्वाहे पुनः शब्दस्य अध्यारः नैव कर्तव्यवादिमतं मीमांसकस्य वर्तते। परम् अस्माकं वैयाकरणानां तादृशः अर्थाध्यारः नास्ति। मीमांसकानां मतमपि न युक्तं, नैयायिकानां मतमपि न युक्तं। कुतः? अत्र वैयाकरणाः वदन्ति भाष्यस्य एकं वचनं वर्तते, उच्चरितः एव शब्दः अर्थप्रत्यायकः न अनुच्चरितः। पश्यतु, शब्दाध्यारवादः इत्यस्य को अभिप्रायः? तत्र शब्दस्य अस्मृतिः
उच्चारणं तु नास्ति, अथवा मानसज्ञानम् इति वक्तव्यं भवेन्न। अस्मर्यमाणः शब्दः मानसज्ञानविषयः वा शब्दः उच्चरितः न भवति। अतः अनुच्चरितः शब्दः प्रतीतिं न जनयति इति वैयाकरणानां भाष्यकाराणां मतं वर्तते। अतः शब्दस्य अध्यारं शब्दबुद्धिं कृत्वा उच्चारणं विना नैयायिकैः यस्तावत् शाब्दबोधः प्रोक्तः स शाब्दबोधः अस्माभिः वैयाकरणैः नैव स्वीकार्यः। एतावता शब्दाध्यारवादः नैयायिकानां नैव युक्तः। मीमांसकानां यस्तावत् अर्थाध्यारवादः सोऽपि न युक्तः। कुतः तत्रापि शब्दः अनुच्चरितः, तेन शब्दानुच्चारणे सति या अर्थोपस्थितिः सा अर्थोपस्थितिः शाब्दबोधप्रयोजिका भवितुं नार्हति। किन्तु अस्माकं यस्तावत् अर्थाध्यारवादः वैयाकरणानां स भिन्नः। वैयाकरणाः किं वदन्ति भवन्तः जानन्त्येव सर्वे। यथा सत्यभामा इति पदं कस्मिंश्चित् मांसपिण्डविशेषे सक्तं वर्तते। देवदत्त इति पदं कस्मिंश्चित् मांसपिण्डविशेषे सक्तं वर्तते। यस्मिन् काले सत्यभामा इति पदद्वयस्य समुदितस्य पदद्वयघटितस्य, पदद्वयं नाम सत्याभामा, एतद् पदद्वयघटितस्य सत्यभामा इति समुदितस्य मांसपिण्डविशेषे शक्तिग्रहः भवति, तस्मिन्नेव काले श्रोत्रा प्रत्येकं पदेपि शक्तिग्रहः क्रियते। अर्थात् तस्मिन् मांसपिण्डविशेषे यथा सत्यभामा इति समुदितस्य पदस्य शक्तिग्रहः, तस्मिन्नेव काले सत्या इति पदस्य भामेति पदस्यापि तस्मिन्नेव अर्थे शक्तिग्रहः जायते। अतएव किं भवति, सत्यभामा इत्युच्यमाने यथा तस्याः बालिकायाः बोधः जायते, तद्वदेव सत्या इति उच्यमानेपि अथवा भामा इति उच्यमानेपि तादृशस्य बालिकारूपस्य अर्थस्य उपस्थित्यनन्तरं तस्याः एव बोधः जायते। एवं स्थितिः वर्तते। अतएव अस्माभिः उच्यते पदार्थबोधनेच्छया पदैकदेशस्य प्रयोगः। किन्तु पदैकदेशस्य तत्र यदि शक्तिर्न भवति तदा पदार्थोपस्थितिर्न भवति। पदार्थोपस्थितिं विना कथं शाब्दबोधः। अतः अस्माभिः वैयाकरणैः इदमुच्यते तत्र पदशक्तिग्रहकाले पदैकदेशस्यापि तस्मिन्नेव पदार्थे शक्तिग्रहः। अतएव जयप्रकाश इति उच्यमाने यथा व्यक्तिविशेषः अस्माभिः अवबुध्यते अवगम्यते, तद्वदेव जयः इति उच्यतां प्रकाशः इति उच्यतां वा तस्य अर्थस्य प्रतीतिर्भवति। तद्वदेव वाक्यार्थबोधनेच्छया वाक्यैकदेशोऽपि प्रयुज्यते। यथा द्वारं पिदेहि इति वाक्यं वर्तते। अस्माभिः यथा पदे शक्तिः अङ्गीक्रियते तथैव पदसमूहभूते वाक्येऽपि विशिष्टे अर्थे शक्तिः अङ्गीक्रियते। एवं पिदेहि इति वाक्यस्य द्वारकर्मक पिधाने शक्तिग्रहः। अतएव द्वारं पिदेहि इति वाक्यश्रवणानन्तरं द्वारकर्मक पिधानम् इत्यस्य विशिष्टस्य अर्थस्य अवगतिर्जायते। तर्हि यस्मिन् काले द्वारं पिदेहि इति पदसमूहस्य वाक्यस्य द्वारकर्मक पिधाने शक्तिः, तस्मिन्नेव काले द्वारम् इति पदस्य विशिष्टे अर्थे शक्तिग्रहो जायते। पिधेहि इति पदस्यापि द्वारकर्मक पिधाने शक्तिग्रहः जायते। अतएव इदानीं किं भवति, द्वारं पिधेहि इति वाक्यशक्त्या यथा द्वारकर्मक पिधानस्य उपस्थितिः भवति तथैव द्वारमिति केवलम् उच्यते तदापि द्वारकर्मक पिधानम् इत्यस्य उपस्थितिः बोधः भवति। अतएव वाक्यार्थबोधनेच्छया वाक्यैकदेशः अपि प्रयुज्यते इति वैयाकरणाः वदन्ति। अतः किं जातम् इदानीं, तत्र पिधानम् इत्यादिकं यस्तावत् अर्थः सोऽपि अर्थः द्वारमिति पदेनैव उपस्थापितः, शक्त्या उपस्थापितः, न तु पदं विना पदशक्तिं विना तस्यापि पिधानस्य उपस्थितिर्नास्ति। अतः शब्दवाच्यः एव इयान् भेदः।
द्वारं पिधेहि इति उच्यमाने तत्र द्वारं पिधेहि इति विशिष्टेन पदसमुदायेन तादृशः विशिष्टः अर्थः उपस्थापितः, अथवा द्वारम् इति पदेन द्वारम् उपस्थितं, पिधेहि इति पदेन पिधानम् उपस्थितं। केवलं द्वारं पिधेहि वा यदा उच्यते तदा द्वारम् इति वाक्यैकदेशेन सम्पूर्णः वाक्यार्थः उपस्थाप्यते। एतावता अस्माकं मते यस्तावत् अर्थाध्यारवादः स अर्थाध्यारवादः नाम पदं विना अर्थप्रतीतिर्न अपितु पदैकदेशेन वाक्यैकदेशेन पदैकदेशशक्त्या वाक्यैकदेशशक्त्या वा यत्र अर्थो उपस्थिति स एव अस्माकम् अर्थाध्यारवादः। अतः किं भवति इदानीं मीमांसक मते अर्थाध्यारवादे उपस्थितः अर्थः शब्दवाच्यः न भवति। मनमते उपस्थितः अर्थः अर्थाध्यारवादे तत्र वाक्यैकदेश शक्त्या उपस्थापितः भवति। सः शक्तिभाष्यः भवति, आकांक्षाभाष्यः न भवति। इयान भेदः वैयाकरणानां मीमांसकानां वर्तते। अतः प्रकृते इदानीं पश्यन्तु पश्य मृगो धावति। मृगो धावति इत्यत्र धावति इत्यत्र धावनस्य कर्मत्वेन यदा पश्य इत्यत्र अन्वयः क्रियते, दृशि क्रियायाम् अन्वयः क्रियते, तदा कर्मत्वं केन उपस्थाप्यम् इदानीं सन्देहः भवति। तदा उच्यते शब्दाध्यारवादः अपि आगच्छति, अर्थाध्यारवादः अपि आगच्छति। कर्मत्ववाचकं किमपि पदं नास्ति। यथा हरिं भजति इत्यत्र कर्मत्ववाचकम् अमिति पदं वर्तते। अमिति पदेन कर्मत्वम् उपस्थापितं भवति। प्रकृते धावनस्य कर्मत्वम् अवगम्यते, कर्मत्वस्य अवगतिर्वर्तते, शाब्दबोधे कर्मत्वं भासते, किन्तु कर्मत्वोपस्थापकं किंचित् अमिति पदं नास्ति। अमादिपदं, यतोहि कर्मत्वोपस्थापकं नैव केवलम् अमपदं। कर्मत्वं क्वचित् अम्पदेन उच्यते, क्वचित् तापदेन उच्यते, षष्ठ्यापि उच्यते, पंचम्यापि उच्यते इति गतदिने एकस्मिन् व्याख्याने अस्माभिः प्रतिपादितम्। अतः कर्मत्वम् इदानीं पदेन नैव उपस्थापितं भवति। इदानीं कर्मत्वस्य बोधः करणीयः। तदा नैयायिकाः आगच्छन्ति। शब्दाध्यारवादः यदा अग्रे कृत्वा अस्माभिः विचार्यते तदा का स्थितिः पश्यतु। अत्र कर्मकारकं भवति धावनं, तद्वाचकः वस्तुतः धातुः, कर्मोपस्थापकं धावतीति तिगन्तं वा। तत्र धातुः तिगन्तम् उभयं प्रातिपदिकं नास्ति। अतः अप्रातिपदिकत्वात् अत्र द्वितीयायाः योग्यता एव नास्ति। द्वितीयायाः, तृतीयायाः, चतुर्थ्याः, पंचम्याः कस्याश्चिदपि विभक्तेः अप्रातिपदिकत्वात् योग्यता नास्ति। अतः कर्मत्ववाचकं पदम् अत्र आनेतुं न शक्यते, अध्याहारः कर्तुमेव न शक्यते। एतावता कर्मत्वं केनचित् पदेन नैव उपस्थापितं। तदा किं भवति? नैयायिकानां मतमत्र भवद्भिः किञ्चित् अवगन्तव्यम्। नैयायिकाः एकं वाक्यमहं वदामि। अत्र प्रायेण भ्रान्तिरपि अस्माकं जायते छात्राणां। नीलः घटः इति वाक्यं सर्वैः सर्वदा शाब्दबोधे उच्यते। नीलो घटः इत्यत्र मतद्वयम् अस्माभिः पठ्यते। एकं मतं प्रकारतावादिमतं, द्वितीयं मतं संसर्गतावादिमतम् इति भवद्भिः ज्ञायते। प्रकारतावादिमतम् इत्यस्य को अभिप्रायः, संसर्गतावादिमतम् इत्यस्य को अभिप्रायः। तदा एवं स्थितिः भवति। प्रकारतावादिमते नीलपदोत्तरा या सुविभक्तिः तस्याः सुविभक्तेः अभेदः अर्थः। एवञ्च अत्र पदार्थत्रयं भवति। तत्र नीलपदेन नीलत्वविशिष्टः नीलः पदार्थः उपस्थाप्यते। सुपदेन अभेदस्य उपस्थितिः, घटपदेन घटस्य उपस्थितिः, घटपदोत्तरा या सुविभक्तिः तया सुविभक्त्या एकत्वम् उपस्थाप्यते, तस्य इदानीं प्रयोजनं नास्ति, भवेन्नाम। तर्हि यदा नीलपदेन नीलपदार्थस्य उपस्थितिः, सुपदेन अभेदस्य उपस्थितिः, अर्थात् सुपदनिष्ठा या शक्तिः तया शक्त्या इदानीम् अभेदस्य उपस्थितिर्वर्तते। अर्थात् सुपदनिष्ठ शक्ति ज्ञानाधीना अभेदो उपस्थितिः। अतः अभेदः पदार्थः भवति।
पदार्थानां पदनिष्ठ शक्ति ज्ञान स्थिति विषयः अस्मिन् संदर्भे पदार्थैक देशः पदार्थत्वम् इदानीं न विचार्यते। इदानीं पदार्थः अर्थात् पदनिष्ठा या शक्तिः तया शक्त्या यस्तावत् अर्थः अवगम्यते स अर्थः पदार्थः। यस्तावत् पदार्थः भवति न्यायमते तस्य पदार्थस्य संसर्गतया भानं न भवति, अपितु प्रकारतया विशेष्यतया वा भानं भवति। अतएव नीलपदार्थः सुपदार्थे अभेदे तत्र गच्छति, संबंधः वर्तते, तत्र महान् विचारः कृतः। तत्र अभेदः इत्यत्र यः भेदः भेदाभावः तस्मिन् भेदे स्वनिष्ठ प्रतियोगिता निरूपकत्व संबंधेन नीलपदार्थस्य अन्वयः भवति। पुनः सुप्रत्यार्थस्य अभेदस्य भेदाभावस्य स्वरूप संबंधेन घटपदार्थे अन्वयः। किं जातम्? इदानीम् इदमेव वाच्यं यस्तावत् नीलपदनिष्ठ शक्त्या उपस्थापितः नीलपदार्थः सः प्रकारः न संसर्गः, किन्तु सुपदार्थे अभेदे जेन संबंधेन गच्छति स संबंधः इदानीं शक्तिभाष्यः नास्ति, अपितु आकांक्षया प्रतीयते। येन केनापि पदेन स्वनिष्ठ प्रतियोगिता निरूपकत्वस्य संसर्गस्य उपस्थितिर्नास्ति, अपितु आकांक्षया उपस्थितिः। यः आकांक्षया ज्ञायते सः संसर्ग मर्यादया भासते, अर्थात स संसर्गतया भासते। संसर्ग मर्यादया यस्य प्रतीतिः स एव संसर्गः, सः प्रकारः विशेष्यः न भवति इति नैयायिकानां मतम्। किन्तु यस्य अर्थस्य पदनिष्ठ शक्त्या उपस्थितिः, यस्य अर्थस्य पदज्ञानानन्तरं शक्तिय स्मरणानन्तरं अर्थस्य स्मृतिः यदा अस्ति स अर्थः तावत् प्रकारः भवति अथवा विशेष्यः भवति। अतएव अभेदः नीलं प्रति विशेष्यः, घटं प्रति प्रकारः, अभेदस्तावत् प्रकारतावादी मते संसर्गः न भवति पदजन्यो उपस्थिति विषयत्वात्। एवञ्च नीलो घटः इत्यत्र शाब्दबोधः प्रकारतावादी मते नीला भिन्नः घटः, अर्थात एवमपि वक्तुं शक्यते नील विशिष्ट भेद विशिष्टाभाववत् अभाववान घटः, अर्थात नील पदार्थः भेदे, भेद पदार्थः अभेदे, अभेद पदार्थः घटे। अतः पदनिष्ठ शक्ति ज्ञानाधीनो उपस्थितिः यस्य अर्थस्य भवति स अर्थः न्यायमते प्रकारत्वेन प्रतीयते, विशेष्यत्वेन वा प्रतीयते। यस्य अर्थस्य पदनिष्ठ शक्त्या उपस्थितिर्न भवति, अपितु पदानां परस्परं समविभ्यारवशात् आकांक्षावशात् यस्य अर्थस्य उपस्थितिः स एव अर्थः संसर्गतया भासते। अतः यस्य प्रकारतावादिनः मते अभेदः सुप्रत्यार्थः पदार्थः तदा स प्रकारः भवति। संसर्गतावादी मते किं भवति? नीलो घटः इत्यत्र सुपदस्य कश्चन अर्थः एव नास्ति। सुपदेन एकत्वं प्रतिपादनीयं, तच्च एकत्वं घटपदोत्तराया सुविभक्तिः तया विभक्त्या प्रतीयते। अतः नीलपदोत्तराया सुविभक्तिः सा सुविभक्ति न कमपि अर्थं ब्रूते, अतः साधुत्वार्थिका एषा सुविभक्तिः। किन्तु नीलपदार्थस्य घटपदार्थे अभेद प्रतीतिः जायते अस्मिन् मतेपि, तदा अभेदः कथं प्रतीयेत इति प्रश्नः। तदा तैः संसर्गतावादिभिः नैयायिकैः प्रोच्यते स अभेदः संसर्गमर्यादया आकांक्षा प्रतीयते। आहत्य किमागतम्? इदानीम् अभेदः प्रतीयते, किन्तु अभेदः यस्य कस्यचित् पदस्य शक्त्या नैव प्रतीयते, शक्तिभाष्यः नास्ति। अतः अभेदः प्रकारोऽपि न भवति, विशेष्यः अपि न भवति, अपितु संसर्गतया प्रतीयते। तदा शाब्दबोधः भवति अभेद संबंधेन नील विशिष्टः घटः। एवं रीतिः तेषां वर्तते। अन्ते इदमेव वक्तव्यं किमागतं? यदा पदनिष्ठ शक्त्या उपस्थितः अर्थः तदा न्यायमते प्रकारः विशेष्यः। यदा पदनिष्ठ शक्त्या उपस्थापितः न भवति तदा तु तदा किं भवति? सः संसर्ग एव इति शब्दाध्यारवादिनः नैयायिकाः वदन्ति। तर्हि पश्यतु, पश्य मृगो धावति इत्यत्र धावति इति पदानन्तरं
कर्मत्ववाचकस्य शब्दस्य योग्यता नास्ति इति कृत्वा अत्र कर्मत्ववाचकम् अम इत्यादिकं पदम् अध्यार्तुं न शक्यते। पदस्य शब्दस्य अध्याहारः भवितुं नार्हति इति कृत्वा अत्र कर्मत्वम् इदानीं पदनिष्ठ शक्ति विषयः नास्ति, अपितु आकांक्षया प्रतीयते। शब्दाध्यारवादे कर्मत्वं पदार्थः न भवति, अतः अपदार्थः प्रकारतया विशेष्यतया वा न प्रतीयते इति कृत्वा शब्दाध्यारवादी मते प्रतीयमानं कर्मत्वं संसर्गतया एव प्रतीयते न तु प्रकारतया। तदेव इदानीं वदति पश्यतु किं वदति ग्रन्थकारः। अयं तु विशेषः तिङन्तोपस्थापितायाः क्रियायाः क्रियान्तरं प्रति विशेषणत्वेपि शब्दाध्यारवादे कर्मत्वं संसर्ग एव न तु प्रकारः न वा विशेष्यः। कुतः शब्दाध्यारवादी मते नैयायिक मते स एव प्रकारः विशेष्यः वा भवति यः पदार्थः भवति। पदार्थः नाम पदनिष्ठ शक्ति ज्ञानाधीनो उपस्थिति विषयः भवति, स एव पदार्थः, तस्यैव प्रकारत्वं विशेष्यत्वं वा अंगीक्रियते। इदानीं शब्दाध्यारवादी मते शब्दस्य अध्यारः कर्तुमेव न शक्यते, अतः अमादि शब्देन कर्मत्वस्य उपस्थितिर्नास्ति इति कृत्वा अत्र कर्मत्वं कुत्र कर्मत्वं धावन् दृशि क्रियोर् मध्ये यः संबंधः कर्मत्वं तच्च कर्मत्वं संसर्ग मर्यादया भासते, संसर्गतया एव भासते, प्रकारतया न भासते। किन्तु अस्माकं वैयाकरणानाम् अर्थाध्यारवादीनां नये प्रकारत्वेपि इष्टापत्तिः। तर्हि अस्माकं किं मतम्? अत्र वैयाकरणाः वदन्ति यस्य अर्थस्य पदेन उपस्थितिर्नास्ति सः अर्थः संसर्ग एव भवति इति सत्यं, किन्तु पदेन उपस्थापितः अर्थः प्रकारः यथा भवति तथा संसर्गोऽपि भवितुमर्हति। भवद्भिः इदं ध्येयं। वैयाकरणाः किं वदन्ति? अपदार्थः प्रकारः विशेष्यः न भवति। अपदार्थः पदेन यस्य उपस्थितिर्नास्ति, अर्थात आकांक्षया यः प्रतीयते सः प्रकारः विशेष्यः न भवति, संसर्ग एव भवति। किन्तु पदार्थः यथा प्रकारः विशेष्यः भवति तथैव संसर्गोऽपि भवितुमर्हति। किन्तु नैयायिकाः वदन्ति पदार्थः सर्वदा प्रकारतया विशेष्यतया वा प्रतीयते। मन्मते यः पदार्थः भवति स प्रकारः भवति, विशेष्यः भवति इत्यत्र विप्रतिपत्तिर्नास्ति। किन्तु पदजन्योपस्थिति विषयः पदार्थः यथा प्रकारतया भासते, विशेष्यतया भासते, तथैव संसर्गतयापि भासते इति अर्थाध्यारवादीनाम् अस्माकं वैयाकरणानां मतम्। अत्र किं भवति अर्थाध्यारवादी? पश्यतु, पश्य मृगो धावति। शब्दाध्यारवादिनः ये नैयायिकाः सन्ति ते तु शब्दम् अध्याहृत्य कर्मत्वस्य बोधं वदिष्यन्ति, आहोसित आकांक्षया वदिष्यन्ति। तत्र शब्दाध्यारस्य अत्र योग्यता नास्ति। अतः तन्मते नैयायिकमते इदानीम् आकांक्षया एव कर्मत्वस्य प्रतीतिः, तस्य कर्मत्वस्य संसर्गतया एव भानं वक्तव्यम्। मम मते अर्थाध्यारवादी मते वैयाकरणमते किं भवति? वाक्यैकदेशन्यायेन वाक्यार्थबोधनेच्छया यथा संपूर्णं वाक्यम् अस्माभिः प्रयुज्यते तदवदेव संपूर्णस्य विशिष्टस्य वाक्यार्थस्य अवबोधाय वाक्यैकदेशस्यापि प्रयोगः भवति। अतः इदानीं मन्मते कर्मत्वम् अंतर्भाव्य वाक्यशक्त्या उपस्थितिर्भवति। अत्र कर्मत्वम् अमादिपदशक्त्या नैव उपस्थापितं, किन्तु पश्य मृगो धावति इति यद् वाक्यं तद्गता या शक्तिः तया शक्त्या विशिष्टस्य अर्थस्य उपस्थितिः। अर्थात् पश्य मृगो धावति इति पदसमूहस्य वाक्यस्य कुत्र शक्तिः वर्तते? तदा उच्यते मृगकर्तृक धावन कर्मक दर्शने। अतः कर्मत्वमपि वाक्यशक्त्या इदानीम् उपस्थापितं भवति। अतः कर्मत्वम् अस्माकं मते पदार्थः, पदार्थस्तावत् यथा प्रकारः भवति, पदार्थः यथा विशेष्यः भवति, अर्थात् पदार्थस्य यथा प्रकारत्वेन प्रतीतिः, विशेष्यत्वेन वा प्रतीतिः, तथैव
संसर्गत्वेनापि प्रतीतिः भवितुम् अर्हति इति वैयाकरणमतम्। अतः इदानीं किमायातम् अस्माकं मते अत्र कर्मत्वं यतः वाक्यशक्त्या उपस्थापितं पदार्थः भवति शक्तिभाष्यः, अतः शक्तिभाष्यस्यापि संसर्गत्वम् अस्माभिः अंगीकृतम्। अतः कर्मत्वं संसर्गतयापि अत्र उपस्थितं भवति, प्रकारतयापि तस्य भानं भवितुम् अर्हति इति वैयाकरणमतम्। अतः किन्तु अत्र यदा शाब्दबोधं भवन्तः सर्वे वयं वा कुर्मः, तत्र किं कुर्मः? मिश्रणं कुर्मः। शाब्दबोधेपि कथं संसर्गतावादिनये बोधः, कथं वा प्रकारतावादिमते बोधः, सर्वदा ध्यानं देयं। यथा नीलो घटः इत्यत्र कः बोधः? सर्वस्मिन् मते उच्यते नीला भिन्नो घटः, एवं नास्ति। संसर्गतावादिमते शाब्दबोधः वक्तव्यश्चेत् अभेद संबंधेन नील विशिष्टः घटः। कथम एवं उच्यते? नील विशिष्टः घटः इति उच्यमाने पदार्थद्वयमेव अस्ति इति प्रतीयते। तत्र नील पदार्थस्य घट पदार्थे वैशिष्ट्यं प्रतिपादनीयं केन संबंधेन? अभेद संबंधेन। नीला भिन्नो घट इति उच्यते चेत् कति पदार्थाः कुत्र अन्वयः इति भानं न भवति। वस्तुतः एवं बोधः प्रकारतावादी मते। प्रकारतावादी मतेपि कथं बोधः कर्तव्यः तदहं किञ्चित् वच्मि। अत्र नैयायिकाः ये सन्ति ते अवश्यं जानन्ति। तत्र नील विशिष्टः यः भेदः, तद् विशिष्टः यः अभावः, तादृशाभाव विशिष्टः घटः, तेन सम्यक् अवगतिर्भवति। इदानीं नील विशिष्टः भेदः, तत्र वैशिष्ट्यं किं? भेद विशिष्टः अभावः, तत्र वैशिष्ट्यं केन संबंधेन? अभावस्य घटे वैशिष्ट्यं केन संबंधेन? यदा उच्यते तदा आकांक्षया कस्य प्रतीतिः, शक्त्या कस्य प्रतीतिः न्यायमते सम्यक् अस्माभिः द्रष्टुं शक्यते। अतः वैयाकरणानां मते पश्य मृगो धावति इति वाक्यजन्यबोधे कर्मत्वं पदार्थः वर्तते इति कृत्वा प्रकारतयापि भानं संसर्गतयापि भानम्। इदानीं प्रकारतया यदा भानं तदा कथं भवति पश्यतु। तदा एवं भवति, किं वक्तव्यं तदा? मृगकर्तृक धावन कर्मकं त्वत्कर्तृकं प्रेरणा विषयीभूतं दर्शनम्। अर्थात धावनस्य पूर्वं कर्मकारके अन्वयः, कर्मकारकस्य दृशि क्रियायाम् अन्वयः प्रकारतावादी मते। संसर्गतावादी वस्तुतः शाब्दबोधः कर्मकं कर्मकम् इति न वक्तव्यम्, अपितु शाब्दबोधरीतिः शुद्धा रीतिः एवं भवति। मृगकर्तृक धावन विशिष्टं प्रेरणा विषयीभूतं त्वत्कर्तृकं दर्शनम्। धावनस्य दृशि क्रियायां वैशिष्ट्यं च न्याय दिशा कर्मत्व संबंधेन अथवा अस्माकं दिशा क्रिया कर्म भाव संबंधेन वैशिष्ट्यं यदा उच्यते तदा सुस्पष्टतया प्रकारतावादः संसर्गतावादः इमौ द्वौ वादौ प्रतीयेते। नो चेत् संसर्गतावादे कथं बोधः, प्रकारतावादे कथं बोधः, सुस्पष्टतया अस्माकं ज्ञानं नैव जायते। अतः अस्माभिः सर्वदा शाब्दबोधकरणे इदम् अवश्यं ध्येयम्। शब्दाध्यारवादी मते वस्तुतः एक विधा एव बोधः। सच बोधः कथं भवति? तत्र मृगकर्तृक धावन विशिष्टं दर्शनं वैशिष्ट्यञ्च कर्मत्व संबंधेन। यतो हि तन्मते कर्मत्वं पदार्थः नास्ति, शब्दो उपस्थितं नास्ति, अतः कर्मत्वं तावत् इदानीं संसर्गतया एव प्रतीयते। संसर्गत शब्दाध्यारमते एवं स्थितिः वर्तते। अतएव इदानीं वदति किं वदति पश्यतु। अयं तु विशेषः किगन्तोपस्थापितायाः क्रियायाः, क्रियायाः धावनक्रियायाः क्रियान्तरं प्रति अर्थात् दर्शनक्रियां प्रति विशेषणत्वेपि शब्दाध्यारवादे कर्मत्वं संसर्ग एव न तु प्रकारः अपदार्थत्वात्। यः अपदार्थः सः उभयेषां मते संसर्ग एव इत्यत्र विप्रतिपत्तिर् नैयायिकस्यापि नास्ति, वैयाकरणस्यापि नास्ति। किन्तु अर्थाध्यारवादे यदा कर्मत्वं पदार्थः तदा उभयम् अस्माकं सम्मतम्। पदार्थः प्रकारः अपि भवितुमर्हति, विशेष्यः अपि भवितुमर्हति, तद्वदेव संसर्गः अपि भवितुमर्हति। तस्य पदार्थस्य संसर्गतयापि भानं भवितुम् अर्हति इति वैयाकरणाः वदन्ति अर्थाध्यारवादिनः। तदेव वदति न तु प्रकारः अपदार्थत्वात्। अर्थाध्यारवादे तु प्रकारत्वेपि इष्टापत्तिः अपि न संसर्गत्वेपि। अर्थाध्यारवादिनये प्रकारत्वं संसर्गत्वं उभयम् इष्टम् इदानीं ग्रन्थकारः वदति। अग्रे पचत् इत्यादौ धातुपात फलस्यापि इत्थमेव मतभेदेन व्यवस्था। इदानीं
दृष्टान्तः एकः दीयते। वदति यथा पश्य मृगो धावतीत्यत्र क्रियान्तरं प्रति क्रिया यदा विशेषणं भवति तदा शब्दाध्यारवादे कर्मत्वं संसर्ग एव अपदार्थत्वात्, अर्थाध्यारवादे प्रकारत्वं संसर्गत्वं उभयं कर्मत्वस्य इष्टम् इति उक्तम्। इदानीं वदति पचत् इत्यादि स्थले तद्वदेव व्यवस्था कर्तव्या। पचत् इत्यत्र किं भवति कथं भवति इति अवगन्तव्यम्। भवन्तः जानन्त्येव नैयायिकाः एकम् अपूर्वं वचनं कल्पयन्ति। तेषां वचनं वर्तते क्रियाविशेषणानां कर्मत्वं क्लीवत्वं च इति वचनम्। इदं च वचनम् अपूर्वं तेषां। वैयाकरणाः वदन्ति इदं वचनम् अपूर्वं नास्ति अपितु न्यायतः सिद्धमिदं वचनम्। क्रियाविशेषणानां कर्मत्वं कर्तुरीप्सितमं कर्मेति सूत्रेण सिद्धम्। इदानीम् अतिदेशवचनं नैव अपूर्वम् अपितु अनुवादकम् इदं वचनम् इति वैयाकरणाः वदन्ति। भवन्तः जानन्त्येव फलाश्रयस्य सर्वं वदामि चेत् कालः गच्छति, अतः लाघवेन वदामि। फलाश्रयः यः भवति तस्य फलाश्रयस्य कर्मसंज्ञा कर्तुरीप्सितमं कर्मेति सूत्रेण विधीयते इति मतं वर्तते। चैत्रः तण्डुलं पचति इत्यत्र पचधात्वर्थः फलं विक्लित्तिः। विक्लित्तिरूपस्य फलस्य आश्रयः यस्तावत् तण्डुलपदार्थः तस्य तण्डुलपदार्थस्य किं भवति कर्तुरीप्सितमं कर्मेति सूत्रेण कर्मसंज्ञा जायते। अतः तण्डुलस्य कर्मसंज्ञा कर्तुरीप्सितमं कर्मेति सूत्रेण भवति इति अस्माभिः ज्ञायते। फलाश्रयस्य इदानीं किं भवति समवायसम्बन्धेन विक्लित्तिरूपस्य फलस्य फलाश्रयः यथा तण्डुलः तस्य कर्मत्वं तथैव विक्लित्तिरूपं यत् फलं तत् फलं स्वस्मिन्नपि तिष्ठति। तदा केन सम्बन्धेन तिष्ठति तादात्म्येन। फलं विक्लित्तिः व्यपदेशिवद्भावेन विक्लित्तिरूपे फलेऽपि तिष्ठति, फलाश्रयत्वम् अङ्गीक्रियते। अतः विक्लित्तिरूपस्य फलस्य स्वयं विक्लित्तिः आश्रयभूता। अतः व्यपदेशिवद्भावेन तादात्म्येन फलाश्रयत्वं सर्वत्र फलस्य वर्तते। अतः फलांशः यः धात्वर्थः तस्यापि फलाश्रयत्वात् कर्तुरीप्सितमं कर्मेति सूत्रेण कर्मसंज्ञा जाता। यदा कर्मसंज्ञा भवति तदा तत्र द्वितीया वक्तव्या। यथा पचति इत्यत्र कर्मसंज्ञकः विक्लित्तिरूपः पदार्थः, कर्मवाचकः धातुः, तस्मात् द्वितीया भाव्यं। द्वितीया न भवति, कुतः अयोग्यत्वात्। पचति इत्यत्र तु द्वितीया न जाता, किन्तु यथा कर्मकारके अभेदेन अन्वितं यद् विशेषणं तत्रापि द्वितीया भवति। यथा नीलं घटम् आनय भीष्मं कटं कुरु, तद्वदेव पचति इत्यत्र विक्लित्तिरूपे पदार्थे अभेदेन अन्वितः यः पदार्थः शोभनादि पदार्थः अस्तोकादि पदार्थः सः पदार्थः अपि कर्मकारकं कर्मवाचकं तदा अस्तोक प्रातिपदिकं भवति। तत्र द्वितीयायाः योग्यता वर्तते। अतः धातोः द्वितीया वक्तुं न शक्यते, तिङन्तात् द्वितीया वक्तुं न शक्यते, किन्तु धात्वर्थ फल रूपे कर्मणि अभेदेन अन्वितः यस्तावत् अस्तोकादि पदार्थः तदवाचकं प्रातिपदिकं, तस्मात् प्रातिपदिकात् द्वितीया भवति। अतएव अस्तोकं पचति इत्यत्र कर्मणि द्वितीया इति सूत्रेण द्वितीया जायते। अतः अत्र पश्यतु, अस्तोक पदार्थस्य क्रियाविशेषणस्य कर्मत्वं नैव आतिदेशिकम् अपितु कर्तुरीप्सितमं कर्मेति सूत्रेण सिद्धम्। तत्र सम्बन्धः आतिदेशिकः इति तु अन्या कथा, किन्तु कर्तुरीप्सितमं कर्मेति सूत्रेण अत्र कर्मसंज्ञा, कर्मणि द्वितीया इति सूत्रेण तत्र द्वितीया। तत्रापि एकवचनं नपुंसकं, कुतः क्रिया तावद् असत्त्वभूता, तत्र लिङ्गं संख्या वा नास्ति। अतः औत्सर्गिकम् एकवचनम् अथ च सामान्यं नपुंसकम्, अतएव अस्तोकं पचति इति भवति। शाब्दबोधस्तावत् अस्तोका भिन्ना या विक्लित्तिः तज्जनकः वर्तमानकालिकः एकत्वविशिष्टः यः कर्ता तद्वृत्तिः व्यापारः इति व्यापारमुख्यविशेषकः शाब्दबोधः अस्तोकं पचति इत्यत्र जायते। इदानीं
किं करणीयमस्ति, विक्लित्ति रूपं यत् फलं तस्य फलस्य यथा अनुकूलत्व संबंधेन क्रियायां व्यापारे अन्वयः तद्वदेव व्यापारं प्रति क्रियां प्रति कर्मकारकं विक्लित्ति रूपं फलम्। अतः कर्मत्वेनापि क्रियायां विक्लित्तेः अन्वयः कर्तव्यः। इदानीं तच्च कर्मत्वं प्रकारतया भासते संसर्गतया वा भासते इति प्रश्नः भवति। तदा शब्दाध्यारवादिमते नैयायिकमते अत्रापि कर्मत्वं संसर्गतया एव भासते न तु प्रकारतया। कुतः? अत्रापि शब्दस्य अध्याहारः कर्तुं न शक्यते अयोग्यत्वात्। अतः प्रतीयमानं भासमानं कर्मत्वं संसर्गतया एव शाब्दबोधे तन्मते प्रतीयते। किन्तु अस्माकं अर्थाध्यारवादिमते यथा पच धातोः विक्लितौ व्यापारे च शक्तिः तथैव विक्लित्ति कर्मक व्यापारेपि तस्यैव पदस्य शक्तिः अंगीक्रियते। अतः कर्मत्वमपि पदनिष्ठ शक्तिज्ञानाधीनो उपस्थिति विषयः पदार्थः भवति। पदार्थः यः भवति वैयाकरणानां मते सः पदार्थः प्रकारः विशेष्यः संसर्गः त्रयमपि भवितुमर्हति। अतः मनमते वैयाकरणमते अर्थाध्यारवादिमते अत्र कर्मत्वं प्रकारतयापि प्रतीयते अथ च विशेष्यतयापि प्रतीयते। कुतः? क्रियां प्रति कर्मत्वं प्रकारः, फलं प्रति कर्मत्वं विशेष्यम्, अथ च यदि पदार्थः संसर्गतया प्रतीयते इति मदमस्माकं तदा कर्मत्व संबंधेन विक्लित्ति विशिष्टः व्यापारः एवमपि प्रतीतिः। तदा कर्मत्वं अर्थाध्यारवादिने संसर्गतयापि प्रतीयते इति वैयाकरणाः वदन्ति। यथा पश्य मृगो धावति इत्यत्र धावनक्रियायाः दृशिक्रियायां कर्मत्वं शब्दाध्यारवादि मते संसर्गत्वेनैव प्रतीतिः, अर्थाध्यारवादिमते संसर्गत्वेन प्रकारत्वेन उभयथा प्रतीतिः। तथैव पचति गच्छति इत्यादिषु तिङन्तस्थलेषु फलस्य क्रियायां प्रतीयमानं कर्मत्वं शब्दाध्यारवादिनये तत्र आकांक्षाभास्यत्वात् संसर्गत्वेनैव प्रतीयते कर्मत्वम्। अर्थाध्यारवादिमते वाक्यैकदेशन्यायेन यैस्तावत् शाब्दबोधः अंगीक्रियते तादृशानां वैयाकरणानां मते पदार्थत्वात् प्रकारः अपि भवति विशेष्यः अपि भवति अथ च तत्र संसर्गत्वेनापि कर्मत्वस्य प्रतीतिः भवितुम् अर्हति इति वैयाकरणाः वदन्ति। तदेव वदति पचत् इत्यादौ धातुपात् फलस्यापि इत्थमेव मतभेदेन व्यवस्था। अतएव तत्समानाधिकरणे शोभनं पचत् इत्यादौ द्वितीयैकवचनोत्पत्तिः। अतएव इत्यस्य फलस्य कर्मत्वादेव पचति गच्छति पठति इत्यादिषु तिङन्तेषु सर्वत्रैव यस्तावत् धात्वर्थः फलांशः स च फलांशः व्यापारांशं प्रति कर्म भवति। अतएव तस्मिन् फले अभेदेन अन्वितं यद् यद् विशेषणं भवति तत्र तत्र द्वितीया भवति। तत्समानाधिकरणे अर्थात् तत्र अभेदेन अन्वितं यद् विशेषणं तस्मात् विशेषणवाचकात् प्रातिपदिकात् द्वितीया जायते इति सामान्य नियमः। क्वचित् अपवादः वर्तते यथा प्रकृत्यादिभ्यः उपसंख्यानम् इत्यत्र सुखेन याति दुःखेन याति इत्यादिषु क्रिया विशेषणेपि तृतीया विभक्तिर्जायते विशेष नियमात्। किन्तु सामान्य नियमेन सर्वत्रैव क्रिया विशेषणे द्वितीया एव भवति। एवञ्च अत्र तदेव वदति अतएव अर्थात् फलस्य धात्वर्थ व्यापारं प्रति कर्मत्वादेव तत्समानाधिकरणे फलसमानाधिकरणे अस्तोकादौ शोभनं पचत् इत्यादौ शोभनम् अस्तोकम् इत्यादौ द्वितीयैकवचन उत्पत्तिः। कर्मणि द्वितीया भवति तत्रापि एकवचनमेव। कुतः? फलं धात्वर्थः असत्त्वभूतत्वात् तत्र संख्यायाः प्रतीतिर्नास्ति अतः एकवचनं, लिङ्गस्य प्रतीतिर्नास्ति अतः सामान्ये नपुंसकम्, अतः एकवचनं द्वितीयायाः अथ च नपुंसकलिङ्गं जायते। एकः प्रसङ्गादुच्यते सर्वत्र सर्वैः पृच्छते अस्तोकं पचति इत्यत्र कर्मणि द्वितीया। अस्तोकं पाकः यदा कृदन्तप्रयोगः भवति तदा अस्तोकम् इत्यत्र षष्ठ्या भाव्यं। कुतः? कर्मणि द्वितीया इत्यस्य अपवादभूतं सूत्रं भवति कर्तृकर्मणोः कृति। अतः कृज्योगे द्वितीयां प्रबाध्य षष्ठ्या भाव्यं षष्ठी कुतो न जायते तदा शेखरे नागेशेन उत्तरं दत्तं। कर्तृकर्मणोः कृति इत्यत्र
यत्र कुत्रापि कर्तृवाचकात् षष्ठी भवति सर्वत्र कर्ता धात्वर्थे भेदान्वयी एव। कर्तुः कदापि क्रियायाम् अभेदेन अन्वयः नास्ति। अतः कर्तृसाहचर्यात् यत् कर्म भेद संबंधेन धात्वर्थ क्रियायाम् अन्वेति तादृश कर्मवाचकात् प्रातिपदिकादेव तत्र षष्ठी भवति। अस्तोकं पाकः इत्यत्र पाकस्य कृदन्तत्वेपि अस्तोक रूपं कर्म तावत् अभेदेन क्रियान्वयी, अतः भेदेन क्रियान्वयी नास्ति इति कृत्वा अत्र स्तोकम् इत्यत्र कर्तृकर्मणोः कृति इति सूत्रेण षष्ठी न भवति, अपि तु द्वितीया एव भवति। एवञ्च स्तोकं पाकः इत्येव न तु अस्तोकस्य पाकः। पुनः अस्तोकः पाकः इत्यपि प्रयोगः भवति यदा धात्वर्थ क्रियायाम् अस्तोक पदार्थस्य अन्वयः न क्रियते, अपि तु घया प्रत्ययेन उपस्थापिता सिद्धा या क्रिया तस्यां क्रियायां यदा अस्तोकस्य अन्वयः तदा तु वचनं लिंगं सर्वं भवति। अतः स्तोकः पाकः, अस्तोकौ पाकौ, अस्तोकाः पाकाः एवं रूपेण भवन्ति। अतः भवद्भिः सर्वैः इदम् अवश्यं ज्ञेयं, प्रसङ्गादिदम् अस्माभिः अत्र प्रतिपादितम्। शोभनं पचति इत्यादौ द्वितीयैकवचनोत्पत्तिः, तथैव अग्निष्टोमेन यजेत् इत्यादौ तृतीयोत्पत्तिश्च संगच्छते। अत्र यद्यपि वैयाकरणरीतिर्भिन्ना, लघुमञ्जूषायाम् अयं महान् विषयः एकस्मिन् दिने अहं प्रतिपादयामि। अत्र मनोरमाकाराः शब्दरत्नकाराः वदन्ति मीमांसा दृष्टिमादाय। मीमांसकैः किमुच्यते? अग्निष्टोमेन यजेत। अत्र लोडर्थः लिङ्गर्थः भावना। तत्र भावना विषये तत्र भावना द्वेधा अस्ति, शाब्दी भावना, आर्थी भावना। लिङ्त्वेन लोट्त्वेन तप्रत्ययः शाब्दी भावनां ब्रूते। इदानीं शाब्दी भावनां त्यजामः, यस्याः भावनायाः आवश्यकता वर्तते तां भावनाम् आनयामः। अत्र आख्यातत्वेन तप्रत्ययेन आर्थी भावनायाः प्रतीति। तस्यां भावनायाम् आकाङ्क्षात्रयं भवति। सा च आकाङ्क्षा किं भावेति इति फलाकाङ्क्षा, केन भावेति इति करणाकाङ्क्षा, कथं भावेति इति कर्तव्यताकाङ्क्षा। इति कर्तव्यताकाङ्क्षा इत्यस्य अभिप्रायः वर्तते तत्र कर्तव्यस्य विशेषः इति कर्तव्यता। यथा कश्चन मुख्यः यागः भवति, मुख्यः यागः यथा तरसपूर्णमासयागः, तस्य उपकारकाः अङ्गभूताः यागाः भवन्ति। अतः मुख्या क्रिया दरसपूर्णमासयागक्रिया, तस्याः क्रियायाः विशेषक्रिया का, तदा इति कर्तव्यतायां प्रयाजानुयाजाः तत्र विशेषक्रियाः इति कर्तव्यतात्वेन तत्र अन्वीयन्ते। अर्थात यत् सामान्यं कर्म भवति तदुपकारकं यद् विशेषक कर्म तदेव इति कर्तव्यता शब्देन प्रोच्यते मीमांसाशास्त्रे। अस्तु, तत्रापि अस्माकं प्रयोजनं नास्ति। इदानीं भावनायां यदा फलाकाङ्क्षा भवति, किं भवेत् इत्याकाङ्क्षायां, तदा स्वर्गादि फलं तत्र भाव्यत्वेन अन्वेति, फलत्वेन अन्वेति। एवञ्च स्वर्गं भावेत् इति जातम्। केन भावेत् इति करणाकाङ्क्षायां तत्र समानपदेन उपस्थापितः यागादिरेव तत्र भावनायां करणं भवति। अर्थात् यागादिरेव करणत्वेन भावनायाम् अन्वेति। अतः यागः करणं भवति, धात्वर्थः यागः भावनायां करणम्। अतः तस्मात् करणवाचकात् धातोः तृतीया भवितुं नार्हति अयोग्यत्वात्। किन्तु तस्मिन् यागे अभेदेन अन्वितः तत्र अग्निष्टोम पदार्थः यः वर्तते तदपि करणं, तदवाचकं प्रातिपदिकम् अग्निष्टोम पदं, तस्मात् तृतीया भवति। यथा अस्तोकं पचति कर्मरूप फले सामानाधिकरण्यात् शोभनम् इत्यत्र द्वितीया, तदवत् धात्वर्थ कर्ण सामानाधिकरण्यात् अग्निष्टोमेन इत्यत्र तृतीया। यद्यपि नागे समते द्वयोः क्रिययोः संबन्धद्वयमेव प्रतिपादितं, क्रियाकर्म भावः क्रियाकर्तृभावः। पश्य मृगो धावत् इत्यत्र धावन दर्शनयोः क्रियाकर्म भाव संबंधः, पचति भवति इत्यत्र तत्र क्रियाकर्तृभावः, पाकक्रिया भवनक्रियां प्रति कर्तृ भवति इति तु अंगीक्रियते। किन्तु अत्र क्रिययोः क्रियाकरण भावः अंगीकृतः। प्रायेण तत्र मंजूषायां सप्रकारः खण्डितः, सप्रकारः एकस्मिन् दिने अवश्यम् अस्माभिः अत्र पाठ्यते। अग्निष्टोमेन यत् इत्यादौ तृतीयोत्पत्तिश्च संगच्छते। एवं प्रकारेण इदानीम् एतावत्पर्यन्तं प्रतिपादितं। कालः इदानीं सम्पूर्णः। अत्र बहवः विषयाः सन्ति,
स्वः अत्रैव वयं ब्रूमः। इदानीं वयं चिन्तयामः शाब्दबोधप्रक्रिया प्रचलति, तया प्रक्रियया साकं ग्रन्थपङ्क्तिः अग्रे सरेत् इति कामना अस्ति। अतः मासत्रयाभ्यन्तरे सम्यग् रूपेण अस्य कारकप्रकरणस्य यदा पाठः सम्पूर्तिं गच्छति तदनन्तरम् अत्रैव परिभाषेन्दुशेखरस्य सम्पूर्णां भूतिं टीकां पाठयामः। यतोहि भूतिटीका काशीपरम्परायाम् अवश्यं पाठ्यते च। अतः कारकप्रकरणस्य समाप्त्यनन्तरं केचन ग्रन्थाः सन्ति, ते ग्रन्थाः अवश्यं परम्परायां पाठनीयाः सन्ति। भवन्तः अत्र प्रतिदिनम् आगच्छन्ति इति अस्माकं सौभाग्यम् अस्तु। एतावदेव उक्त्वा अहं विरमामि।